उदाकरात्मोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकम् अनायकैकनायकं विलासिते भजैजगं नताशुभाशुनाशकं नमामि तं विनायकं नतेतरातिभीकरं नवोदितात्मभास्वरं नमः सुरारिनेचरं नमामि कामदुर्धरं सुरेश्वरं निजेश्वरं गजेश्वरं गणेश्वरं महेश्वरं नमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दलेदरोदरं वरं मरेवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतं नमस्करोमि भास्करम् अकिञ्चनार्तिमार्जनं चिरन्तनोति भाजनं पुरारिभूषणं वरं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं जगद्दयाविभूषणं समूलदानवारणं भजे पुराणकारणं नितान्तकान्तकान्तिमन्तकान्तकर्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनं उदाकरे निरन्तरं वसन्तमेव योगिनं तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरे नमो नमः प्रजल्पति प्रभाकरे हृदि स्मरामहेश्वरम् अरोगतां सुतोषितां सुसाहितीं सुभद्रतां सदायुरायुरष्टभूतिमाप्नुतैति शोचिराम्